गुरुभ्यो नम ओ तत्सत् ओकद महाकाय महा लंबोदरंगजाननम विघ्न विनाशक प्रणमाम्यह अथ विकृतिरहस्यम ओषिवाच त्रिदोदिता सा सात्कीर्वा चंडिका दुर्गा भद्रा भगवती ये योग निद्रा हरेक्ता महाकालितमो गुना मधु तुष्टा युष्टाबंबुजन दशवक् नेत्रादश भुजा दश पादंजन जनप्रभा विशालया राजमाना त्रिंशल्लोचन मालया स्फुरत दशन दंष्ट्रासा भीम रूपापि भूमिपा रूप सौभाग्य कांतीनं सा प्रतिष्ठा महाश्रिया खड्ग बाण गदा शूल शंख चक्र भुषुंडे परिघङ्कारमुखं शीर्षं निश्चोतदृधिरङ् दधौ एषा सा वैष्णवी मायामहाकालीदुरत्यया आराधिता वशीकुर्यात्पूजा कर्तुश्चराचरं सर्वदेवशरीरेभ्य याविर्भूतामितप्रभा त्रिगुणा सा महालक्ष्मी साक्षा महिषमर्दिने श्वेता शुश्वेतन मंडला रक्तमान रक्त नीलजंघोन्मदा शुचित्रजघना चिंत्र माल्यांबर विभूषणा ्राणुलेपना कान्तिरूपसौभाग्यशालिनी अष्टादशभुजा पूज्या सा सहस्रभुजा सती आयुधान्यत्र वक्ष्यन्ते दक्षिणाथकरक्रमात् अक्षमाला च कमलं बाणसीकुलिशङ्गदा क्रङ्षुलङ्परशु शङ्खघण्टाचपाशकः शक्तिर्दण्डश्चर्मचापङ्पानपत्रङ्कमण्डलुः अलङ्कृतभुजा मेभिरायुधैकमलासनं महालक्ष्मीमिमां नृप पूजयत् सर्वलोकानां स देवानां प्रभुर्भवेत् गौरीदेहात् समुद्भूता या सत्त्वैकगुणाश्रया साक्षात् सरस्वती प्रोक्ता शुम्भासूरनिबर्हिणे दधौ चष्टभुजामानमुषलेशूलचक्रभ्रेत् शङ्खं घण्टां लङ्गलञ्च कार्मुकं वसुधाधिप एषा सम्पूजिता भक्त्या सर्वज्ञत्वं प्रयच्छति निशुम्भमथिनीदेवि शुम्भासुरनिर्बर्हिणी इत्युक्तानि स्वरूपाणि मूर्तिनं तव पार्थिव उपासनं जगन्मातुः पृथगा संनिशामया महालक्ष्मीर्यदा पूज्या महा सरस्वती दक्षिणोत्तरयोः पूज्ये पृष्ठतो मिथुनत्रयं विरिञ्चीश्वरया मध्ये रुद्रगौर्या च दक्षिणे वामे लक्ष्म्या ऋषिकेशः पुरतो देवतत्रयम् अष्टादश भुजा बामे बामे चाशन दक्षिणे अष्ट भुजा लक्ष्मी महती समर्चे अष्टादश भुजा चैषा यदा पूज्या न राधिप दशानना चाष्ट भुजा दक्षिणोत्तरयोस्तदा काल मृत ौ च सङ्पूज्यौ सर्वारिष्टप्रशन्तये यदा चष्टभुजा पूज्य शुम्भाशुरनिबर्हिणी नवस्यशक्तयः पूज्यस्तथा रुद्रविनायकौ नमो देव्या इति स्तोत्रैर्महालक्ष्मीं समर्चयेत् अवतारत्रयर्चायां सत्रा मंत्रास्त्र दशराया चैषा पूज्या भुजाचैशा पुच्छा महिषा मर देने सरस्वती ईश्वरी पुण्य पापानं सर्वलोक महेश्वरी पूजिता सा प्रभु पूजा यज्ञगतंधत्रिंचंडिकं भक्तबत्सलाम अर्घ्यादीभीरलंकारेर गंध पुष्पयस थक्षतयी धूपेर दी नानावक्ष्य समन वितयी बलिना मांग्शे न प्रणामाचमनी येन चन्दनेन सुगन्धिना साकर्पूरैश्च ताम्बूलैर्भुक्तिभावसमन्वितै वामभागे अग्रतदैत्यच्छिन्नशीर्षं महासुरं पूजा येन प्राप्तं सायुज्यमीषया दक्षिणे परतः सिंहं समग्रं धर्ममीश्वरं वाहनं पूजयत्येव्याधृतं येन चराचरं तत्कृताञ्जलिर्भुत्वा सुवितचरितैर्मयीः एकेन वा मध्यमेन नैकनेतरयरिह चरितार्धन्तु न जपेचपंश्चित्रमवाप्नुयात् स्तोत्रमन्त्रैस्तु वित्ते मं यदि वा जगदम्बिकां प्रदक्षिणा नमस्कारान् कृत्वा मूर्ध्निकृताञ्जलिः क्षमापयज्जगद्धत्रिङ्मुहुर्मुहुरतन्द्रितः प्रतिश्लोकञ्च जुहुयात् पायशङ्किलसर्पिशा जुहुयात्स्तोत्रमन्त्रैर्वाचण्डिकावै शुभं हवे नमो नमः पदैर्देवीं पूजयत्सु समाहितः प्रयतः प्राञ्जलिप्रः प्राणानारोप्य चत्मनि शुचिरं भावयत् ते विं चंडिकां तन्मयो भवेत एवं या पूजयत् भक्त्या प्रत्यहं परमेश्वरिं भुक्त्वा भोगां यथा देवी सायुज्य मप्नुयात् यो ना पूजयते नित्यं चंडिकां भक्तवत्सलां भक्त भस्मे कृत्यास्य पुन्यानि निर्दयेत् परमेश्वरी तस्मात् पूजय भूपाल सर्वलोक महेश्वरी यथोक्तेन विधानेन चंडिकां सुखमाप्स्यसी इति श्री मार्कण्डेय पुराणे वैकृतिक रहस्यं समाप्तम् ओम तत्सत् यदक्षरं परिभ्रष्टङ्मात्राहीनं च यद्भवेत् पूर्णं भवतु तत्सर्वं त्वत्प्रसादात्महेश्वरी ओ